ज्योतिकाः धर्मवरोधमागतस्वभावो अमेविस्वरूपगुङ्गाभ्ययतो विभागो वसं समर्पयामि वर्षान्ते आत्मनीयं जलं समर्पयामि उपवस्त्रं समर्पयामि उपवस्त्रान्ते आत्मनीयं जलं समर्पयामि ब्रह्मसूत्रं समर्पयामि ब्रह्मसूत्रान्ते द्वियाचमनीयं जलं समर्पयामि गन्धानुलेपनं होमाद्वां गन्धर्वाय गणात्वाम् इन्द्रत्वां बृहस्पतिः त्वामोखदे सोमो राजा विद्वान्यन्मादमुच्यता अक्षान्नवी मदान्तह्यवप्रिया यदूकथा यतोकतस्वभानवो प्राणविषया मदीयो जान्वित्रते हरेः पुष्पंचा पुष्पमालां समर्पयामि बिल्वपत्रं समीपत्रं समर्पयामि नानाप्रद्रव्याणि सौभाग्यसिन्दूरं समर्पयामि सिन्दूरं गोवनं रक्तं सौभाग्यं प्रियवर्धनं सुबुधं कामदं चैव सिन्दूरं प्रतिगृह्यतां सौभाग्यसिन्दूरं समर्पयामि सुगन्धितैलमत्रानुलेपनं होमात्रम्बकञ्जजामहे सुगन्धिं पतिवटनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् सुगन्धितैलमत्रानुलेपनं समर्पयामि धूपदीपप्रज्वाल्यः धूपं दीपं सन्दर्शयामि ओम् धूर्वदितं भयं धूर्वा महादेवानाम् अधिवनितमगुंगवितमात् अमृतमं निजतमं देवभूतमं चन्द्रमा मनसो जातचक्रोः सूर्यो वजायता श्रोत्राङ्गायुजमानसमुखा जमिदजायता धूपं दीपं सन्दर्शयामि हस्तो प्रक्षालने विद्युत्पुष्पं संस्थाप्य नैवेद्योपरि पुष्पं प्रक्षवेता ओम नाभ्यायासेदान्तरजगुंभेजोर्जोः समवर्तता वजामो मृतः सोत्रा तथा लोकानाकल्पयन् नैवेद्यं नैवेद्यान्ते आत्मनीयं जलं समर्पयामि धेनुमुद्रान् द्वादशमुद्रान् योनिमुद्रां प्रकर्षयेत् प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा चक्षुषे स्वाहा श्रोत्राय स्वाहा भाते स्वाहा मनसे स्वाहा मध्ये मध्ये पानीयमुद्रापोषणं जलं समर्पयामि ऋतफलान्ते मुक्तधाते सफलताम्बूलं समर्पयामि स दक्षिणाद्रव्यं समर्पयामि कृतायाः पूजायाः सात्पुण्यार्थे प्रदक्षिणां समर्पयामि दक्षिणान्ते प्रदक्षिणां यादगानि पापानि जन्मान्तर्गतानि जातानि धर्माणि नश्यन्तो प्रदक्षिणां पदे पदे हस्ते जन्मादाय पदेन पूजनकेन कर्मणः श्री दुर्गा देवताः प्रियन्तान् मम समर्पणवृद्धिः आराधित्या ओम जले ज्वाला तले ज्वाला ज्वाला पर्वतपर्वतके त्रैलोक्यव्यापिनी ज्वाला ज्वाला देवी नमोस्तुते ज्वाला मालिनी नमः ह्रीं नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि ओम मायिदगुं अभिः प्रजननामे अदुदतवीरगुं सर्वगणगुं नर्तये आत्मधनि प्रजाधनि पशुधनि लोकधन्न भयधनि अग्निः प्रजां बहुलां मे करोद्वान्नां पयोरयितो वस्मासु दत्ता ओम जय